श्रीमते रामानुजाय नमः श्रीमते निगमान्तमहादेशिकाय नमः श्रीकोदण्डपानिकरुणास्तुतिः वन्दे वेङ्कटशेषार्यं वत्सवंशिरोमनिं वास्य श्रीवरदाचार्यातनयं करुणानिधिं श्रीदम्बभाजां परिहर्तुमीक्षां पादं हरे संश्रयितुं सदैव बीदं भवं द्रावयितुं जवेन कोदण्डपानेः करुणां नमोऽस्मि रघुवरकरुणे करुणा तव यदि पुरतस्तदा किमस्त्यर्थं प्रभुरपि जगतां महितसतु भवति नुतो भवत्पदत्वेन नेदं जगत् हरिरवेत् न च तं स्वयं सह श्रीदं पदं भवति नो भवनां च तस्य मोदं परं कथमुपै तु जनः च सर्वः कोदण्डपाणि करुणे करुणां विना ते अहो मे सम्मोहो भवति सति दयदये अप्युद्धारे श्रीदारे कृपणमिह कञ्चित् श्रितवतः य एष स्वप्रीत्यै निहितमपि मिथ्यास्तवचः तथा तथ्यं मत्वा न गणयति कञ्चित् परमपि भ्रान्तः श्रान्तस्त सुखालोक सुखालोकलिप्सुया वासाभासे वसन्तो मन्दामृताद्रि भवधनगदव्यापाङ्गाधृतस्त्वं मुक्त्वा मुग्धं मुखं ते मुदमपि सदनं रामचन्द्र क्षमस्व सायं प्रात धर्मं तव मुखकमलास्वादनं कर्म नित्यं त्यक्त्वा सेवां त्राज्ञारेपि निखिलफला पादिनीं रामचन्द्र मुग्धः कञ्चित् श्रितोऽहं विभृति कृतदीहि तस्य सम्पत्तिवृद्धिं वाञ्छन् सदा तत् सदनमपि तथा ह्याञ्चितो वञ्चितोऽस्मि सुधामनि सुधामनि क्षित दुर्गते सद्गते किमती परम नरम पर नरंश्रय तो्रय नहो परम यदि तवो दयो मयि तदा आदा आदाश्रिता पृच्छा कथम समय प्राप्य चोक्त निजाते पश्चात्व विद्युपजनित धराशे स्थिराशे दरेशे नालं ह्यायो व्यायायाश्रितैः बहुलः कालमीक्षस्व कञ्चित् कष्टं स्पष्टं रुतेत्यं वदति जनयसि प्रार्थनां रामचन्द्र अन्यादृक्षमदीय दिव्यसुषमासेवाक्रियाद्यक्षणे प्रध्वस्ता किल कल्मषे न तजने पाश्चान्त्यसेवाफलं किं कुर्यामिति चिन्तये स तु ममा जानन्मनो याचते निःशेषाद्यहतिं मुहुर्मुहुरुति स्मेरो रोऽि सीतापते श्रीकोदण्डपानि समाप्तम्